मान्याः सर्वेभ्यः नमस्कारः भवद्भ्यः। आगच्छन्तु अद्यतनकक्षायाः आरम्भं कुर्मः। यथा वयं जानीमः एव यत् वयम् अमरकोशः इत्याख्यं ग्रन्थं पठन्तः स्मः। तत्रापि प्रथमस्य काण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे 15 पाठः गतपाठः प्रवृत्तः। तत्र ब्रह्मणः 20 नाम्नाम् अस्माभिः अ, पठनं क्रियमाणम् अस्ति। अग्रे आरम्भात् पूर्वं मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। अस्तु, अद्य तावत् अस्माकं क्रमे 16 पाठः अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य आरब्धः भवति। गते पाठे तावत् ब्रह्मात्मभूसुरज्येष्ठः परमेष्ठी पितामहः हिरण्यगर्भो लोकेशः स्वयंभूश्चतुराननः इति एतेन पद्येन ब्रह्मा इत्यादीनां कतिपयानां ब्रह्मणः पर्यायवाचकानां शब्दानाम् अस्माभिः निर्वचनं सव्युत्पत्तिकं श्रुतम्। एषु 20 नामसु अवशिष्टानि कानिचन यानि नामानि तानि अधुना वयं पठामः। ततः पूर्वं येन पद्येन इमानि नामानि उच्यन्ते तत्पद्यम् एकवारं वदामः, उच्चारणं कुर्मः। धाताब्जयो निर्द्रुहिणो विरिञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृड्विधिः इति। धाता अब्जयोनिः, द्रुहिणः विरिञ्चिः, कमलासनः, स्रष्टा प्रजापतिः, वेधा, विधाता, विश्वसृट्, विधिः इत्येवं पदच्छेदः अत्र अवगन्तव्यः। इदानीम् एकैकमपि पदं व्युत्पत्तिविचारपुरस्सरं गृहीत्वा चिन्तनं कुर्मः। व्याख्यायाः आलम्बनं स्वीकृत्य। धाता किं वदति अस्मिन् विषये? तत्र व्याख्याता पश्यन्तु। दधाति तावदेव। धाता इत्यस्य को अर्थः? यः दधाति। दधाति इत्यस्य कः अर्थः? दुधाय धारणपोषणयोः इति जुहोत्यादिगणे पठितस्य धातोः अर्थः। तत्र दुधाय इत्यत्र ञकारस्य इतसंज्ञया लोपः भवति। दु इत्यस्यापि आदिरीटुडवः इत्यनेन इतसंज्ञया लोपः भवति। किम् अवशिष्यते? धा। ततः तृच् इति प्रत्ययः भवति। अणुतृचौ इति सूत्रं श्रुतं स्यात् भवद्भिः।
अनेन धा धातोः कर्तृर्थे त्रिच् प्रत्ययः भवति। धा तृ ततः विभक्तिकार्यं कृत्वा धाता यथा कर्तृशब्दस्य कर्ता, पठितृशब्दस्य पठिता, लेखितृशब्दस्य लेखिता तद्वत्, अथवा मातृ इत्यस्य माता, पितृ इत्यस्य पिता यथा भवति विभक्तिकार्यं कृत्वा तद्वत् धातृशब्दस्य धाता, धाता, धातारौ, धातारः इत्येवं रूपाणि भवन्ति। समीचीनम्। तर्हि यः धारणं करोति अस्य समग्रस्यापि विश्वस्य जगतः प्रपञ्चस्य वा धारणं कृतवान् अस्ति, पोषणं पोषयति च, पोषणं च करोति, तादृशः एषः ब्रह्मा धाता इत्यपि उच्यते। समीचीनम्। अग्रिमं नाम अब्जयोनिः इति। समीचीनम्। तत्र पश्यन्तु, अब्जं योनिः अस्य इत्युच्यते। तत्र अब्ज शब्दस्य अर्थः भवति कमलम् इति। शङ्खः इत्यपि अर्थः भवति। अब्जशब्दस्य शङ्खः इत्यपि अर्थः भवति। पुल्लिङ्गे तावत् चन्द्रः इत्यपि अर्थः अस्ति। नपुंसकलिङ्गे अब्जम् एतस्य शङ्खः इत्यर्थः, पुल्लिङ्गे चन्द्रः इति अर्थः। अपि च पद्मं कमलं, नपुंसकलिङ्गे अब्जम् इत्यस्य पद्मम् इत्यपि अर्थः भवति। तत्र भवन्तः पौराणिके वाङ्मये श्रुतवन्तः स्युः, विष्णोः नाभिः कमलरूपः अथवा अब्जरूपः, अथवा विष्णोः नाभौ विशिष्टस्य कमलस्य उत्पत्तिर्जायते, तस्य तस्मात् कमलात् तत्र तस्मिन् कमले ब्रह्मा आसीनः भवति। समीचीनम्। अपि च तत्र योनिः इत्यस्य अपि बहवः अर्थाः भवन्ति। कारणम् इत्यपि अर्थः अस्ति, आकरः इत्यपि अर्थः वर्तते, खनिः इत्यपि अर्थः वर्तते, हम्म? जलम् इत्यपि अर्थः वर्तते, जननाङ्गविशेषः इति बहवः अर्थाः भवन्ति। उत्पत्तिः इत्यपि अर्थः वर्तते। अतः अब्जं नाम कमलं, विष्णुनाभिरूपम् अथवा विष्णुनाभिस्थं कमलं योनिः, उत्पत्तिः वर्तते अस्य ब्रह्मणः इति कारणतः एष ब्रह्मा अब्जयोनिः इति अपि उच्यते। समीचीनम्। अग्रिमं शब्दं पश्यतु, द्रुहिणः। सम्यक्। तत्र कथयति, द्रुह्यति दुष्टेभ्यः। क्रुधद्रुहेर्ष्यार्थानां यं प्रतिकोपः। यं प्रतिकोपः भवति तस्यापि सम्प्रदानसंज्ञा इत्युच्यते खलु। चतुर्थी च सम्प्रदाने भवति इति वयं श्रुतवन्तः स्याम। अतः दुष्टेभ्यः द्रुह्यति इति कारणतः एषः द्रुहिणः अपि अस्ति। तर्हि कथं व्युत्पत्तिः? अत्र पश्यन्तु, अत्र बहुलमन्यत्रापि इति इनच्, हम्म, द्रुह् इति धातोः इनच् प्रत्ययः भवति। समीचीनम्। इनच् इत्यस्य इन इति अवशिष्यते। किम् अवशिष्यते? इन, इन इति अवशिष्यते। तर्हि द्रुह इन मेलयामः, द्रुहि न अट्कुप्वाङ्मं यवायेपि इत्यनेन णत्वं कुर्मः, द्रुहिण विभक्तिकार्यं कुर्मः, द्रुहिणः इति रूपं सिद्धं भवति। हम्म। इतः पूर्वम् अन्यस्य कस्यचित् व्याख्यातुः खण्डनं कृतम् अस्ति।
यद्यपि द्रुहजिघांसायां एतदनन्तरं द्रुहक्षिभ्यामिनन् इति इनन् इति मुकुटः कश्चन व्याख्याता जातः मुकुटाचार्यः तस्य खण्डनं कृतमस्ति तन्न नाम एवं रीत्या व्युत्पत्तिः या उक्ता अनेन मुकुटाचार्येण तन्न युज्यते तत्र कारणमपि दर्शयति किमर्थं न युज्यते द्रुदक्षिभ्याम् इति तत्र पाठात् नाम सूत्रं यथा मुकुटः कथयति द्रुहक्षिभ्याम् इति तथा नास्ति द्रुदक्षिभ्याम् द्रुदक्ष तत्र द्रुह धातुरेव नास्ति अतः मुकुटेन सम्यक् न उच्यते इति उच्यते द्रविणं दक्षिणा इत्युदाहरणात् तत्र एवं सूत्रकरणे उदाहरणमपि दर्शयति द्रविणम् इति उदाहरणं दक्षिणा इति च उदाहरणं तत्र सिद्ध्यति कुत्रापि एवं सूत्रम् उक्त्वा कथं सूत्रम् उक्त्वा द्रुह क्षिभ्याम् एवं रीत्या सूत्रं कुत्रापि न दृश्यते अन्यथा तत्र वृत्तिषु द्रुहिण इत्यपि उदाहरणं स्यात् परन्तु मुकुटस्य एषः दोषः अतः अत्र भवन्तः उणादिसूत्रम् एकम् अस्ति बहुलमन्यत्रापि नाम एषः इनच् प्रत्ययः अन्यस्मादपि धातोः बहुलप्रवृत्त्या भवति क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद् विभाषा क्वचिदन्यदेव एते चत्वारः बहुलस्य अर्थाः भवद्भिः कदाचित् व्याकरणस्य स्वाध्यायकाले श्रुताः स्युः अपि हाँ तर्हि अत्र एका जिज्ञासा इतोपि जायते द्रुह इन नाम इनच् प्रत्ययस्य इन इति अवशिष्टं खलु तर्हि द्रुह इन इति अवस्थायां सार्वधातुक आर्धधातुकयोः इत्यनेन सूत्रेण द्रुहधातोः उकारस्य गुणः खलु स्यात् उकारस्य स्थाने ओ इति गुणः खलु स्यात् गुणे तु सति द्रोह इन द्रोहिण णत्वे च कृत द्रोहिणः इति रूपं खलु स्यात् कथं तर्हि द्रुहिणः इति श्रूयते तत्र कथयति बाहुलकाद् गुणाभावः इति नाम बहुलमन्यत्रापि इत्यत्र बहुलग्रहणसामर्थ्यादेव सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण प्राप्तस्य गुणस्य अभावः भवति नाम अत्र गुणः न भवति अतः द्रुहिणः इति रूपमेव भवति धातुः कः उक्तः जिघांसा द्रुह जिघांसायाम् अत्र पश्यतु हन्तुम् इच्छा जिघांसा भवति अतः दुष्टान् मारयति नाम दुष्टानां मारणं कर्तुं तस्य नाम तादृशद्रोहभावना भवति सज्जनान् तु पाति रक्षति इति भावः तादृशः अस्माकं ब्रह्मा भवति अग्रे विरिञ्चिः इति शब्दः पर्यायशब्दः अग्रिमः एतम् अपि पठामः पश्यामः अस्य व्युत्पत्तिः कथमुच्यते पश्यन्तु विरचयतीति विरञ्चिः नाम विरचनां करोति विशिष्टां रचनां विशिष्टा रचना विरचना अथवा विशेषतया विशिष्टप्रकारेण रचयति इति विरिञ्चिः भवति अत एव तत्र जगतः उत्पादकः ब्रह्मा इत्युच्यते खलु रक्षकः विष्णुः संहारकः शङ्करः एवं खलु वदन्ति वस्तुतः एते वैदिके वाङ्मये एतानि पर्यायनामानि एकस्याः एव शक्तेः वर्तन्ते यदा सः ईश्वरः उत्पत्तिं करोति तदा सः ब्रह्मा यदा पालनं करोति तदा सः विष्णुः यदा संहारं करोति तदा सः शिवः अस्माकं वैदिके वाङ्मये अनेकेश्वरवादः नास्ति तमेकं सद्विप्राः बहुधा वदन्ति बहूनि नामानि सन्ति परन्तु सा सार्वभौमिकी शक्तिः तु एका एव अस्ति ईश्वरः कदापि द्वौ वा त्रयः वा न भवन्ति सम्यक् एवमस्ति अस्तु
तर्हि विरचयति नाम विरचना विशेषेण रचनां करोति इति कारणतः सः विरञ्चिः अस्ति। सम्यक्। अत्र कथं व्युत्पत्तिः दर्श्यते तत् पश्यन्तु। रचा प्रतीयत्ने चुरादिगणस्थः एषः धातुः भवति, अपि च अकारान्तः एषः धातुः भवति। कीदृशः भवति? अकारान्तः। अत्र स्वार्थेणिच् प्रत्ययः क्रियते। किं तत् सूत्रम्? चुरादिभ्यो किं सत्यापपाशरूपवीणा श्लोकलोमत्वच वर्म वर्णचूर्णचुरादिभ्यो णिच् एवमस्ति खलु सूत्रम्। चुरादिभ्यः णिच् नाम चुरादिगणे पठितेभ्यः धातुभ्यः स्वार्थेणिच् प्रत्ययः भवति। स्वार्थः नाम तत्र स्वशब्देन कः गृह्यते? धातुरेव गृह्यते। नाम धातोः स्वस्य यः अर्थः तस्मिन्नेव अर्थे एषः णिच् प्रत्ययः भवति। प्रेरणार्थः णिच् भिन्नः, सः तु हेतुमत्तिच्च इत्यनेन भवति। समीचीनम्। अस्तु, का स्थितिः जाता? राचा णिच्। समीचीनम्। राचा णिच् इत्यवस्थायाम् अतो लोपः। एकक्षणं। अतो लोपः इत्यनेन सूत्रेण चकारोत्तरवर्तिनः अकारस्य लोपः भवति। धातौ यः अकारः अस्ति अत्र पश्यन्तु, राचा, अस्य लोपः भवति। तर्हि किम् अवशिष्यते? रच्। रच् णिच्, णिचः इ भवति। रच् इ, रचि। सम्यक्। ततः उणादिसूत्रमेकमस्ति। अच इहि इति। एतत् सूत्रं किं कथयति? अजन्तात् धातोः स्वार्थे इ प्रत्ययः भवति। क्षणमेकम्। अकारस्य इत्त्वं नुमागमश्च। विरञ्च विरिञ्चि विरञ्चि विरच, हा सम्यक् सम्यक् वदामि। सम्यक् एव चलति अस्माकं गाडी, यानं। भवन्तः स्थितिं लिखन्तः स्युः इति अहं भावयामि। कुत्र आगताः वयं? रचतः राचा इति अकारान्तात् आदौ स्वार्थे णिच् कृतः केन? सत्यापपाश इति सूत्रेण। का स्थितिः जाता? वि उपसर्गमपि स्वीकुर्वन्तु। वि राचा णिच्, णिचः इ अवशिष्यते। चकारस्य इति संज्ञा, णकारस्य इति संज्ञा, इ इति अवशिष्यते। का स्थितिः जाता? वि राचा इ। अन्यत् एकं सूत्रं मया उक्तं खलु, किम्? अतो लोपः इत्यनेन चकारोत्तरवर्तिनः अकारस्य लोपः। का स्थितिः जाता? वि रच् इ मेलनेन विरचि इति जातम्। इदानीम् अजन्तः अस्ति एषः धातु, यतः णिच् इत्यस्य अवशिष्टः यः इकारः सः अच् प्रत्याहारे अन्तर्भवत्येव खलु। अतः अच इः इत्यनेन इकार इ इति प्रत्ययः जातः। का स्थितिः जाता? वि रचि इ। पुनः वदामि, वि रचि इ। अस्याम् अवस्थायाम् एकं सूत्रमस्ति। किम्? णेरणिति। महोदय, वि रचि इव वि रिच इव? न न न रिच तु इतोपि न जातम् अस्ति। धातु रच अस्ति, रिच नास्ति। अस्तु अस्तु। हा, तर्हि स्थितिः जाता वि रचि इ इति अवस्थायाम् एकं सूत्रं णेरणिति। अनिडादौ आर्धधातुके परतः णेः लोपः भवति इति तस्य सूत्रस्य अर्थः। एतेन णिचः लोपः जातः। नाम चि इत्यत्र यः इकारः तस्य लोपः जातः। का स्थितिः अवशिष्टा? वि रच् इ। अधुना यः इ अस्ति सः प्रत्ययः अस्ति, नाम अच इः इत्यनेन विहितः प्रत्ययः अस्ति। णिचः यः अवशिष्टः इः आसीत् तस्य तु लोपः जातः। तर्हि वि रच् इ इति अवस्थायाम् अग्रे पश्यन्तु, विशेषः उच्यते पृषोदरादित्वात्। गतपाठे महती चर्चा प्रवृत्ता पृषोदरादिगणस्य, भवन्तः स्मरेयुः। पृषोदरादीनि यथोपदिष्टम्। विरञ्चि शब्दः पृषोदरादिगणे पठ्यते। एतत् सूत्रं पृषोदरादीनि यथोपदिष्टम् इत्यस्य एव एषा संख्या अस्ति 63109। तस्मिन् सूत्रे एतस्य पाठसामर्थ्यात् अकारस्य इत्थं भवति। तदेव अधुना यथा महोदया उक्तवती। तर्हि पृषोदरादीनि यथोपदिष्टम् इत्यनेन सूत्रेण
रेफोत्रवर्ती यः अकारः तस्य अकारस्य ह्रस्व इकारादेशः भवति। का स्थितिः जायते? वि रिच् इ एतत् जातं खलु। वि रिच् इ अस्याम् अवस्थायां बृहदरादिनि यथोपदिष्टम् इत्यनेनैव नुमागमः अपि भवति। कस्य? रिच् इत्यस्य धातोः एव नुमागमः अपि। नुमः किम् अवशिष्यते? न इति अवशिष्यते। मकारस्य हलन्त्यम् इति इति संज्ञा, उकारः उच्चारणार्थः, अवशिष्यते न इति। नुम अस्ति मित्, अतः मिदचोन्त्यात् परः इति परिभाषया रिच् इत्यत्र यः अस्ति अच्, कः? रेफोत्तरवर्ती इकारः। तस्मात् परतः आगत्य चकारात् पूर्वम् इकारात् च परे आगत्य नुम् तिष्ठति। का स्थितिः जायते? वि रि न च इ। वि रिन् च इ। अधुना भवन्तः नकारस्य अनुस्वारं कुर्वन्तु नश्चापदान्तस्य झलि इत्यनेन। वि रिन् चि। इदानीं किमस्ति तत्? अनुस्वारस्य यै परसवर्णः इत्यनेन अनुस्वारस्य परसवर्णं कुर्वन्तु। ञकारं चथ जज ञ। वि रि ञ च इ मेलयन्तु। विरञ्चि। ततः विभक्तिकार्यं कुर्वन्तु। विभक्तिकार्येण सुबुत्पत्तिः भवति, सुप्रत्ययः आयाति, तस्य ऋत्वविसर्गादिकं कृत्वा विरिञ्चि। विरिञ्चि अत्र पश्यन्तु, विरिञ्चिः इति रूपं सिद्धं भवति। स्पष्टं खलु? विरिञ्चिः इत्यस्य रूपसिद्धिः यदि ज्ञाता तर्हि द्वित्राः अन्येपि विशेषाः अत्र व्याख्यात्रा उच्यमानाः सन्ति, तेऽपि अवगताः भविष्यन्ति। पश्यन्तु किं कथयति। क्वचित् इत्वाभावे विरञ्चिः इत्यपि, नाम बृहोदरादिगणे पाठसामर्थ्यादेव लक्ष्यानुरोधेन च क्वचित् इत्वं नापि भवति। नाम रच इति धातौ रेफोत्तरवर्ती यः अकारः तस्य इत्वं नापि भवति। अतः क्वचित् वाङ्मये ब्रह्मणः पर्यायशब्दः विरञ्चिः, अन्यानि कार्याणि तु पूर्वदेव, णिच् नुम् अपि च इ प्रत्ययः इत्यादिकं सर्वं पूर्वदेव, परन्तु इत्वं क्वचित् नापि भवति। अतः क्वचित् वाङ्मये विरञ्चिः इत्यपि प्रयोगः दृश्यते। तत्र तदेव कथयति अग्रे। चिरं विरञ्चिनं चिरं विरञ्चिः इत्यादौ प्रयोगदर्शनात्, नाम एवं रीत्या वाङ्मये प्रयोगः दृश्यते इति भावः। सम्यक्। अग्रे विरिञ्चः इत्यपि प्रयोगः दृश्यते। यथा शब्दार्णवे विरिञ्चो द्रुहिणः शिञ्जो विरिञ्चिर्द्रुघणो मतः इति शब्दार्णवात्। यथा अमरकोशः एकः कोशः, तद्वत् शब्दार्णवः इत्यपि कश्चन कोशः। सम्यक्। एवं तर्हि तत्र विरिञ्चः इति अपि सिद्ध्यति। कथं? पचाद्यचि, नाम नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यनेन सूत्रेण वि उपसर्गपूर्वकात् रच इति णिजन्तात् धातोः अच् प्रत्ययं कृत्वा नुं तत्तद् तथैव पृषोदरादित्वादेव नुमागमः वक्तव्यः। तां सर्वामपि व्युत्पत्तिमुक्त्वा प्रत्ययभेदः एव। पूर्वम् अस्माभिः अच इः इत्यनेन इ प्रत्ययः कृतः विरिञ्चिः इत्यत्र। विरिञ्चः इत्यत्र वयं किं तत्? नन्दिग्रहि पचादिभ्यः ल्युणिन्यचः इत्यनेन अच् अच् प्रत्ययं कृत्वा विरिञ्च इति अकारान्तम् अच् प्रत्ययान्तमपि शब्दं साधयितुं शक्नुमः। एवं तर्हि वाङ्मये ब्रह्मणः अर्थे त्रिविधाः प्रयोगाः दृश्यन्ते। विरिञ्चिः, विरञ्चिः, विरिञ्चः। अतः ते त्रयः अपि शब्दाः व्युत्पादयितुं शक्यन्ते। वस्तुतः तत्र प्रसिद्धः अधिकेन व्यवह्रियमाणः विरिञ्चि इति शब्दः एव अमरकोशकारेण अत्र उद्धृतः वर्तते। अपि च वस्तुतः अस्माकं पाणिनीयं शास्त्रं तादृशं शास्त्रं वर्तते। वस्तुतः
जगतः कोऽपि शब्दः तादृशः नास्ति यस्य व्युत्पत्तिं वयं न कर्तुं शक्नुमः। पाणिनीयव्याकरणं समग्रव्याकरणम् इत्युच्यते, सम्पूर्णं व्याकरणम् इत्युच्यते। पाणिनीयव्याकरणं च त्रिभिः मुनिभिः पूर्णतान्नीयते। त्रयाणां मुनीनां वचनसमाहारेणैव पाणिनीयं व्याकरणं भवति। यतः उत्तरवर्तिभ्याम् उभाभ्यां ऋषिभ्यां कात्यायनपतञ्जलिभ्यां पाणिनिं पाणिनेः मूलवचनमादाय एव चिन्तनं कृतम् अस्ति। तत्र काचित् न्यूनता, अधिका स्पष्टता, किमपि योजनं तत्सर्वं पाणिनेः सूत्रेषु एव कृतं वर्तते। पाणिनीयं व्याकरणं यदि अपूर्णं किञ्चित्करं तत्र प्रभावरहितं च यदि आभ्याम् अवलोक्यते स्म तर्हि निश्चयेन तत्र कालव्ययं न कुर्वन्ति स्म, पृथक्तया नूतनं व्याकरणं निर्मान्ति, तत्र निर्मातः स्म एतौ द्वौ, कात्यायन पतञ्जलि। परन्तु तैः दृष्टम्, अरे पाणिनिना कृतं कार्यं सामान्यं नास्ति भोः, सः न जानाति इत्यपि नास्ति, सर्वं जानाति, परन्तु अस्तु, अस्माभिः स्वस्पष्टतार्थं तत्र इतोपि किञ्चित् तत्र वचनानि योजनीयानि, अतः योजितवन्तः। एवम् एतदर्थं वदामि यत् पाणिनीयव्याकरणे तादृशं वचनं, नाम अस्मिन् लोके, वेदे वा लोके वा तादृशं वचनं नास्ति यस्य वयम् अन्वाख्यानं पाणिनीयव्याकरणेन न कर्तुं शक्नुमः। निश्चयेन एव कर्तुं शक्नुमः, परन्तु प्रयोगः यः अस्ति सः शिष्टैः कृतः स्यात्। शिष्टाश्च के भवन्ति इति गते पाठे अस्माभिः विस्तरेण चर्चितमेव। अस्तु, अग्रे अस्ति कमलासनः, अग्रिमपर्यायशब्दः। तत्र कथयति, व्युत्पत्तिं विचारयति। किं? कमलम् आसनं यस्य, तावदेव, अत्र क्लेशः एव नास्ति। नाम बहुव्रीहि समासः वर्तते। तत्र कमलशब्दस्य यद्यपि व्युत्पत्तिः गच्छता कालेन अग्रे आगमिष्यति एव, तथापि सामान्यतया वदामि चेत् कं भवति जलं, कं जलं, कम् अलति, अलति नाम अलङ्करोति, नाम जलस्य अलङ्करणं करोति यत्, तत् कमलं भवति। कं जलं, तत् कम् अर्थात् तत् जलम् अलति, अलति अर्थात् अलङ्करोति यत्, तत् कमलं भवति। इदानीं जलस्य इतोपि शोभः वर्धते यदि जले कमलोत्पत्तिः जाता भवति। आसनम् इत्यत्र तु आस उपवेशने इति धातुः भवति, ततः ल्युट् प्रत्ययः भवति, तस्य अनादेशः भवति, आस अन आसन एवं रीत्या रूपं सिद्धं भवति। अतः कमलम् आसनं, कमलासने उपविशति खलु। अस्माकं बहवः देवताः कमलासने उपविशन्ति, बह्व्यः देवताः वा। तत्र सरस्वती अपि पद्मासने स्थिताम् एवं वदन्ति खलु, सापि पद्मासनं, नाम कमलं पुष्पेषु श्रेष्ठम् इति पुष्पेषु श्रेष्ठम् इति कृत्वा तत्र तस्य महत्त्वं सङ्कीर्त्यते। अत एव अस्माकं तत्र राष्ट्रपुष्पमपि अस्ति खलु कमलम् इति स्मरामि। अस्तु, तर्हि कमलम् आसनं यस्य, तादृशं तादृशः एष ब्रह्मा कमलासनः भवति इति। अस्तु, स्रष्टा सृजति, निर्माणं करोति। अत एव पश्यन्तु, तस्य अर्थः उक्तः, सृजति, तावदेव। सृज धातुः भवति सृष्ट्यर्थे। तस्मात् त्रिच् प्रत्ययः भवति, णुल् त्रिचौ इत्यादीनि सूत्राणि सन्ति एव। णुल् त्रिचौ इत्यनेन त्रिच् प्रत्ययः, सृज त्रिच्, सम्यक्। त्रिचः तृ अवशिष्यते चकारस्य, इति संज्ञा भवति सृज तृ। एकं सूत्रमस्ति अस्ति, सृजिदृशोर्झल्यमकिति, अनेन सूत्रेण सृज इति धातोः अम् आगमः भवति। मान्यः कः आगमः? अम्। अम् मित् भवति, तस्य अ अवशिष्यते, अतः मिदचोन्त्यात् परः इति परिभाषया सृज इति धातौ अस्ति यः अच्, कः? ऋ। तस्मात् ऋ वर्णात् परतः आगत्य अम् तिष्ठति। सृ अ ज ति, ततः इको यणचित्यनेन यण् भवति, ऋ एतस्य ऋ भवति, ऋकारस्य रेफः भवति। अतः स्रज, स्रज तृ,
ततः एकं सूत्रं भवति व्रश्च बृहश्च सृज मृज यज भ्राज छशांशः। तेन सूत्रेण जकारस्य षकारः भवति। सृष तृच सृष तृच इत्यवस्थायां सृष तृ इत्यवस्थायां ष्टुनाष्टुः इत्यनेन तृ एतस्य तकारस्य टकारः भवति। स्रष्टृ इति ऋकारान्तशब्दः जायते तथा ततः विभक्तिकार्यं कृत्वा यथा कर्तृ इत्यस्य कर्ता तद्वत् किमस्ति तत् स्रष्टृ एतस्य स्रष्टा स्रष्टारौ स्रष्टारः इति इमानि रूपाणि भवन्ति। अतः सृजति नाम सर्जनं करोति, सृष्टिं करोति इति कारणतः सः ब्रह्मा स्रष्टा इति उच्यते। समीचीनम्। इदानीम् अग्रिमं पश्यामः। प्रजापतिः इति उच्यते। तर्हि पश्यन्तु अत्र षष्ठी समासः अस्ति। प्रजानां पतिः प्रजापतिः। प्रजा शब्दे तु प्र उपसर्गपूर्वकात् जनधातोः उपसर्गे च संज्ञायाम् इत्यनेन डप् प्रत्यये सति प्रजाशब्दः सिद्धः भवति। अग्रे यदा आगमिष्यति तदा वयं विस्तरेण चर्चिष्यामः। सम्यक्। तर्हि प्रजानां पतिः प्रजापति पतिशब्दः तु पाधातोः औणादिके डति प्रत्यये कृत्वा सिद्ध्यति। पूर्वमपि कदाचित् चर्चा जाता आसीत्। स्वातन्त्र्येण पतिशब्दः यत्र आगमिष्यति तत्र तु इतोपि सूक्ष्मतया वयं चर्चिष्यामः। अतः सर्वासामपि प्रजानाम् एषः पतिः अर्थात् स्वामी रक्षकः भवति। अतः ब्रह्मा प्रजापतिः उच्यते। प्रजापति ब्रह्मा इत्येव सर्वदा श्रूयते। वेदाः विसर्ग शाकल्यलोपेन अत्र विसर्गः न श्रूयते। वेदाः इति अस्ति वस्तुतः। कथमस्ति पश्यामः। कोऽर्थः वेदाः विदधाति इति वेदाः। पश्यन्तु तत्र उणादिसूत्रमेकं वर्तते शाकटायन रचितं विधायो वेद च इति वेदादेशः असि प्रत्ययश्च वि उपसर्ग पूर्वकः धा धातुः भवति। समीचीनम्। तस्य वि उपसर्ग पूर्वकस्य धा धातोः स्थाने अर्थात् विधा इत्यस्य स्थाने अनेन सूत्रेण वेद इति आदेशः क्रियते। कः आदेशः क्रियते? वेद। अपि च असि प्रत्ययः अपि क्रियते। असि प्रत्यये इकारः उच्चारणार्थः अस् अवशिष्यते। वेद अस् पूर्वरूपं भवति। क्षन्तव्यम् अतो गुण इत्यनेन पररूपं भवति। नाम वेद इत्यत्र धकारोत्तरवर्ती यः अकारः अस् इति प्रत्ययस्य च अकारः द्वयोः अकारयोः स्थाने परः यः अकारः तस्य यद्रूपं तदेव भवति। नाम अकारः एव भवति। वेधस् इति सिद्धं भवति। तर्हि वेधस् इति शब्दस्य पुल्लिङ्गे वेधाः वेधसौ वेधसः वेधसं वेधसौ वेधसः वेधसा इत्यादीनि रूपाणि भवन्ति। अतः तादृशः एषः ब्रह्मा वेधाः कुतः विदधाति नाम विधानं करोति। विधेः विधानं करोति। अतः वेदाः। विधाता इत्यपि अस्ति। तर्हि तद्विषये किं कथयति पश्यन्तु। कुत्र गतं? विश्वं सृजति विधाता। एतदेव विधाता तु क्लेशः एव नास्ति। धाता इति साधितं खलु पूर्वम्। अतः पृथक्तया न दत्तवान् इति चिन्तयामि। विधाता इत्यस्य अस्ति तत्र अस्ति वेदाः इत्यस्य अनन्तरं विधाता द्रविणे काले। एतत्तु उदाहरणं विः अन्योपसर्गनिवृत्त्यर्थः। विधाता द्रुहिणे कार्ये तत्र विशेष न न एतदेव अस्ति खलु। सत्यं सत्यं मया एव अवधानं न कृतं। सम्यक्। विशेषेण दधाति। पश्यन्तु वेदः एतस्य तु व्युत्पत्तिः अस्माभिः अत्र दृष्टा। कुत्र? विदधाति। विधाता एतस्य व्युत्पत्ति विग्रहः अपि उक्तः अस्ति। विशेषेण दधाति नाम विशेषप्रकारेण धारणं करोति अथवा पोषणं करोति। एतदर्थं
तद् वि उपसर्गपूर्वकात् धा धातोः तृच् प्रत्ययः, यथा धाता इत्यत्र तृजन्तः शब्दः पठितः तद्वत् अत्रापि तृजन्तः शब्दः विधाता विधातृ इति सिद्ध्यति, विभक्तिकार्यं कृत्वा पुल्लिङ्गे विधाता इति रूपं सिद्धं भवति। समीचीनम्। अग्रिमं शब्दं पश्यन्तु। विश्वसृट् इति सन्धिकारणात् दकारः श्रूयते। विश्वसृड् चर्त्वं कुर्मश्चेत् विश्वसृट् विकल्पेन चर्त्वं भवति वावसाने इत्यनेन। अतः प्रथमविभक्तेः एकवचने यदा वयं स्वातन्त्र्येण लिखामः पृथक् कृत्वा तत्र विश्वसृट् विश्वसृड् रूपद्वयं भवति। मूलतः शब्दः तु अत्र विश्वसृष षकारान्तः भवति। कथं भवति पश्यन्तु, अधुनैव ज्ञातं भविष्यति। अत्र पश्यन्तु। आम्, विश्वं सृजति इति अर्थे विश्वम् इति कर्मणि उपपदे सृज धातोः क्विपु इति प्रत्ययः भवति। क्विच्चा इति सूत्रम् एतत् इति चिन्तयामि। सत्सु सत्सु दुषद्रुह जिनी राजामुपसर्गेऽपि क्विप् तत्तु नास्ति। का संख्या दत्ता? एकक्षणं कन्फर्म् करोमि। कुत्र गतम्? का संख्या दत्ता अस्ति? 3276 क्विप्चा क्विप्चा तदेव अस्ति 3276 क्विप्चा। अस्तु, तर्हि विश्व अं सृज क्विप् तत्र उपपदमदिङ् इत्यनेन समासः भवति। ततः सुबोधातु प्रातिपदिकयोः इत्यनेन अम् इत्यस्य लुक् भवति। विश्व अं सृज, क्षन्तव्यं, विश्व सृज इति स्थिते क्विप् प्रत्ययः तु सर्वलोपं प्राप्नोति। सः विषयः पूर्वम् अस्माभिः श्रुतः एव अस्ति। हलन्त्यं लशक्व तद्धिते वेरपृक्तस्य इत्यादिभिः क्विप् सर्वलोपं प्राप्नोति। अतः विश्व सृज, ततः व्रश्च भ्रश्च सृज मृज यज भ्राजच्छशांशः इत्यनेन सूत्रेण जकारस्य षकारः भवति मूर्धन्यः। विश्व सृष, ततः जलाञ्जषोन्त इत्यनेन षकारस्य डकारः भवति। विश्व विश्व सृड्, ततः वावसाने इत्यनेन विकल्पेन चर्त्वं कृत्वा रूपद्वयं प्रथमविभक्तेः एकवचने भवति। विश्वसृड् विश्वसृट्, एवं खलु? एवमत्र ज्ञातव्यम्। अस्तु, अग्रे किमस्ति? विधिः। प्रसिद्धं नाम भवति विधिः अपि। कस्य? ब्रह्मणः। तत्र कथयति विधत्ते इति विधिः। तत्र विधानं करोति यः सः विधिः। विधीयते इत्यपि विधिः भवति। वस्तुतः अत्र उपसर्गे घोः किः उपसर्गार्थे घुसंज्ञकात् धातोः कि प्रत्ययः भवति, परन्तु भावार्थे भवति। एतेन सूत्रेण यः कि प्रत्ययः भवति सः भावार्थे भवति। पश्यन्तु, दर्शयामि इति स्मरन् अस्मि। उपसर्गे घोः किः, अत्र पश्यन्तु। भावे अकर्तरि च कारके, नाम कर्तरि कारके न भवति, कारके अपि भवति, परन्तु कर्तृभिन्ने कारके भावे च कि प्रत्ययः भवति। प्रदिः प्रधिः इत्यादीनि रूपाणि सिद्ध्यन्ति। परन्तु अत्र अस्माभिः या व्युत्पत्तिः उच्यमाना अस्ति तत्र तु विधिः, नाम व्युत्पत्तिं श्रुत्वा किम् अनुभूयते? विधत्ते इति विधिः, नाम विधानं करोति यः सः विधिः, नाम कर्तृर्थे अत्र कि प्रत्ययः उच्यमानः वर्तते। कथं तर्हि एतद् कर्तृर्थे भवेत् कि प्रत्ययः इति चेत् कथयति बाहुलकात् कर्तरि। कृतो बहुलम् इति सिद्धान्तः अस्ति भाष्ये आविष्कृतः। कृत्यलुटो बहुलम् इत्यपेक्षया कृतो बहुलम् इति वक्तव्यम्। अतः कृत् प्रत्ययाः बहुलं प्रवर्तन्ते। बहुलशब्दः तु अस्माभिः बहुधा व्याख्यातः एव, चत्वारः तस्य अर्थाः भवन्ति। अतः क्वचित् लक्ष्यानुरोधेन एषः कि प्रत्ययः भावभिन्नार्थे कर्तृर्थे अपि भवति इति। अतः विधत्ते विधानं करोति इति विधिः इत्यपि अर्थः भवति इति भावः। समीचीनम्।
हम्म। प्रकारान्तरेण अपि व्युत्पत्तिः उक्ता अस्ति, यद्वा अर्थात् अथवा विधविधाने इति धातुः अस्ति। बहुलग्रहणं सर्वम् एतावत् शीर्षासनं न करणीयं चेत् विधविधाने इति स्वीकुर्वन्तु, तस्मात् इन् प्रत्ययं कुर्वन्तु। औणादिकः औणादिकः इन् प्रत्ययः, सर्वधातुभ्यः इन् प्रत्ययः अपि उक्तः अस्ति। न न, एतदेव किम्, इगुपदहात् कित्, सत्यं सत्यम्, इगुपदहात् कित् इति उणादिसूत्रेण इन् प्रत्ययः भविष्यति। एषः इन् च कित् कृतः अस्ति, केन? अनेनैव सूत्रेण, अतः कारणात् गुणः न भवति। नाम अन्यथा विध धातोः उगन्तलघुपदस्य चैतन्येन सूत्रेण इकारस्य गुणः प्राप्तः भवति। तथा चेत् तर्हि विधि इति रूपं न स्यात्, वेधि इति रूपं स्यात्। अत एव इनः कित्वविधानकारणादेव ङिति च इति निषेधस्य उपस्थित्या गुणः न प्रवृत्तः भवति, विधिः इति रूपं सिद्धं भवति। इति 20 नामानि अस्माभिः ब्रह्मणः दृष्टानि। अग्रे तु विष्णोः नामानि अस्माभिः पठिष्यन्ते। 39 अथवा 39 नामानि विष्णोः पठिष्यामः, अग्रिमपाठे पठिष्यामः। अद्यतनपाठस्य उपसंहृतेः पूर्वं भवतां ये प्रश्नाः आसन् तेषां प्रश्नानाम् अधुना चिन्तनं वयं कुर्मः। समूहे प्रश्नः आसीत्, रजनीशमहोदयेन उक्तः, केचन सन्देहाः। हिरण्यगर्भः इति, एकक्षणम्, इतः पठनीयम् अग्रे, तत् किञ्चित् स्मरणार्थमेव स्थापयामि। आम्, टेलिग्राम् मध्ये पश्यन् अस्मि। हिरण्यगर्भः इति साधुविग्रहवाक्यं किं? हिरण्यः गर्भः यस्य, हिरण्यं हिरण्यं गर्भः यस्मिन्, तत्र द्विधा व्युत्पत्ति उक्ता आसीत् खलु ग्रन्थकारेण। अत्र पश्यतु, हिरण्यं गर्भः इव इत्यपि अस्ति। यथा हिरण्यं गर्भः इव, तर्हि अत्र कथं समासः वक्तव्यः? उपमेयसमासः वक्तव्यः। उपमितं व्याघ्रादिसामान्यः प्रयोगः, एवं खलु। व्याघ्रः पुरुषः इव, व्याघ्रपुरुषः इति यथा साधयामः, तद्वत् हिरण्यं गर्भः इव इति उपमितं व्याघ्रादिसामान्यः प्रयोगे इत्यनेन तत्पुरुषः वक्तव्यः। एकः विग्रहः एषः उक्तः, अपरः विग्रहः अपि आसीत् खलु। तद्वा हा, तदण्डम् अभवद्धैमं अस्तु एतत् तद्वा। हा, तद्वा नाम तद् अथवा तत्, भवता एतदपि पृष्टं खलु, तद्वा इत्यस्य को अर्थः? वा इत्यस्य अर्थः अथवा, तत् नाम तत् किम्, तत्र तदण्डम् अभवद्धैमं सहस्रांशु समप्रभम्, नाम तद् अण्डविशेषार्थे हैमरूपे अण्डविशेषार्थे हिरण्यशब्दः यः प्रयुक्तः, तादृशं हिरण्यं गर्भे यस्य, गर्भे अस्य अथवा यस्य, कथञ्चिदपि वक्तुं शक्यते। अतः विग्रहद्वयं व्याख्यात्रा यदुक्तम्, एकं तु अहं चिन्तयामि तदेव, उपमितं व्याघ्रादि, यतः पुरुषः व्याघ्र इव साधयामः उपमितं व्याघ्रादि सामान्यप्रयोगितेन सूत्रेण, तद्वत् हिरण्यं गर्भ इव इति तत्पुरुषपक्षे विग्रहः अत्र करणीयः। अपि च हिरण्यं गर्भे अस्य अथवा गर्भे यस्य इति बहुव्रीहिपरतया वा विग्रहः कर्तव्यः। सम्यक्, भवता किमुक्तं? तदुक्तं हिरण्यगर्भः यस्य, हाँ, वस्तुतः हिरण्यं गर्भः यस्य, तथा विवक्षा यदि अस्ति, यथा भवता विग्रहः दर्शितः, तद् विवक्षानुसारं ब्रह्मणः उत्पत्तिप्रसङ्गे सङ्गतिः अपि यदि अस्ति, तर्हि तथापि विग्रहं स्वीकर्तुं शक्नोति, क्लेशः नास्ति। प्रकरणस्य सङ्गतिः अपि भवेत्, विग्रहं तु वयं कथञ्चिदपि कुर्मः, क्लेशः नास्ति। हा, हिरण्यं गर्भे यस्य इति तु व्याख्यात्रापि उक्तं, हिरण्यं गर्भ उत्पत्तिस्थानम् इति यदि वदामः तथापि विग्रहः शक्यते एव। हिरण्यं गर्भः यस्मिन् इति विग्रहः तु तदेव, वस्तुतः एवमपि शक्यते, परन्तु तदेव वदामि पुनः अपि,
अर्थसङ्गतिः अपेक्षिता नाम ब्रह्मणः व्युत्पत्तिः तथा जाता वा न वा सः अर्थः तत्र सङ्घटितः भवेत्। कथञ्चिदपि विग्रहान् स्वीकर्तुं शक्नुमः। अधिकाय भ्रमाय भवति तर्हि व्याख्यात्रा उक्तं यद् विग्रहद्वयं तत्रापि वयं दार्ढ्यं कर्तुं शक्नुमः। सम्यक्। अपरः प्रश्नः भवतः हिरण्यगर्भः चतुराननम् इति द्वावपि योगरूढः शब्दः वा? सत्यं। कस्यचित् अन्यस्य शब्दस्य योगेन यः शब्दः सिद्धः भवति, समस्तशब्दः समासशब्दः, स योगरूढशब्दः वक्तुं शक्यते, क्लेशः नास्ति। अन्तिमः प्रश्नः भवतः आसीत् लोक ईश इति व्युत्पत्तिः अच् प्रत्ययेन सह उत घञ् प्रत्ययेन कप् प्रत्ययेन सह। हा, सम्यक् पश्यतु, अत्रापि विवक्षानुसारं भवति। इदानीं लोक शब्दः यदि भवता कर्मत्वेन विवक्षितः, यथा लोक्यते अर्थात दृश्यते, जिसको देखा जाता है वह लोक है इति विवक्षा क्रियते चेत लोक्यते इति लोक इति व्युत्पत्तौ लोकृधातोः घञ् प्रत्ययं कृत्वा लोकः शब्दः सिद्धः भवति। लोकते यः सः लोकः इति विवक्षा क्रियते तर्हि पचादि नन्दिगिरिपचादि ण्यच् इत्यनेन अच प्रत्ययान्ततया अपि लोकशब्दः सिद्धः भवितुम् अर्हति। अर्थभेदः भविष्यति। यदि कर्तरि अच् प्रत्ययं करोति तर्हि लोकशब्दस्य को अर्थः भविष्यति? लोकते इति लोकः, मतलब जो देखता है वह लोक है। यदि कर्मणि घञ् प्रत्ययं करिष्यति तर्हि कः अर्थः भविष्यति? लोक्यते इति लोकः, मतलब जो देखा जाता है वह लोक है। एवं रीत्या उभयथापि एतदपि विवक्षानुसारं भवति। आम्, यदि तु कर्मणः विवक्षां करोति तदा तु घञ् एव, यदि कर्तुः विवक्षां करोति तदा अच् एव। तत्र ब्रह्मणः नामसु कर्मत्वेन अस्य सङ्गतिः भवति वा कर्तृत्वेन सङ्गतिः भवति वा इति निर्णयं कृत्वा कामपि यां कामपि अत्र व्युत्पत्तिं स्वीकर्तुं शक्नुमः। घञ् प्रत्ययं वा अच् प्रत्ययम्। ईश शब्दः तद्विषयेपि तथैव अस्ति। हा, ईश शब्दः वस्तुतः इगुपदः अस्ति। अतः इगुपधज्ञा प्रीकिरः कः इत्यनेन क प्रत्ययं कृत्वा ईश शब्दः साधनीयः। यद्यपि कर्तृर्थे अच् प्रत्ययं कुर्मः चेदपि अत्र क्लेशः नास्ति। कुतः? यतः अत्र अच् प्रत्यये सत्यपि कर्तृर्थः एव अवगतः भवति, अपि च कापि हानिरपि नास्ति। हानिः नाम कप्रत्ययस्य विधानं किमर्थं क्रियते? युगपदेभ्यः धातुभ्यः उदाहरणाय बुध धातुः अस्ति, स इगुपद धातुः अस्ति। तत्र किमर्थम् अच् प्रत्ययः न उच्यते, किमर्थं कप् प्रत्ययः उच्यते इति चेत् कप् प्रत्ययस्य कित्वात् पुगन्तलघुपदस्य चैतन्येन प्राप्यमाणः गुणः यः पुगन्तलघुपदस्य इत्यनेन प्राप्यते तस्य निषेधः भवति। किङिति च इत्यस्य उपस्थित्य ईश अतः तत्र बुध धातोः कप् प्रत्ययं कृत्वा बुधः इति रूपं साध्यते। ईश इत्यत्र तु तादृशी समस्यैव नास्ति। ईशधातोः अच् प्रत्ययः कृतश्चेदपि लघुपदगुणस्य तु प्राप्तिरेव नास्ति, यतः अत्र उपधावर्णः लघुः नास्ति, ह्रस्वः नास्ति, अयं तु दीर्घः अस्ति, ईकारः अस्ति। अतः एतादृशसन्दर्भे तर्हि किं करणीयम्? एतादृशसन्दर्भे तर्हि कप् प्रत्ययं वा करोतु अच् प्रत्ययं वा करोतु उभयथापि प्रयोगसिद्धिः भवितुम् अर्हति इति अत्र भवान् अवगच्छतु। मन्ये भवतः प्रश्नानां समाधानं लब्धं स्यात्। पुनरपि शङ्काः स्युः आं तर्हि महोदय, धन्यवादः महोदय। आम् आम् महोदय महोदय, विदधाति अपि च विद्धत्ते, महोदय, अर्थस्य भेदः अस्ति? आमां भेदो भवति। ये धातवः उभयपदिनः सन्ति तेभ्यः आत्मनेपदं क्रियायाः फलं यदा तेन स्वयं कर्त्रा प्राप्यमाणं भवति तदा आत्मनेपदं भवति। परस्मैपदं तु यदा क्रियायाः फलं परैः अन्यैः जनैः प्राप्यमाणं भवति तदा परस्मैपदं भवति। न, तत्तु सत्यं महोदय। मम प्रश्नः अस्ति, हम्म। अ, एकं क्रियापदमस्ति विदधाति, अपरं विदधाति। क्रियापद, हा, विदधाति, अपरं क्रियापदमस्ति विद्धत्ते। हम्म। तत् तत्र तत्र द्वयोः मध्ये कोऽपि भेदः अस्ति महोदय? नास्ति खलु। तत्र नास्ति। धा धातोः आत्मनेपदपक्षे रूपं भवति धत्ते।
परस्मैपदपक्षे रूपं भवति दधाति। धातोः अर्थः समानः, उपसर्गस्यापि अर्थः समानः, परन्तु क्रियाफलप्राप्त्यर्थः भिन्नः। एवं खलु? इत्युक्ते इत्युक्ते महोदय अत्र यत्र वेधा इति व्युत्पत्ति दत्तः तत्र विदधाति इति प्रयोगः कृतः सत्यं सुधा व्याख्यायाः। सत्यं, वेधाः इत्यस्य विदधाति इत्येव अर्थः, परन्तु तत्र वि उपसर्गपूर्वकात् धा धातोः स्थाने वेद इति आदेशः कृतः। स्थानिवद्भावेन अस्मिन् आदेशे विदधा एतस्य अर्थः अपि सङ्क्रान्तः भवति, प्रविष्टः भवति। इत्युक्ते महोदय अत्र अत्र अ, यतोहि परस्मैपद प्रत्ययेन युक्तः हम्म, क्रियापदं सिद्धः अतः अत्र यः क्रियायाः फलः अस्ति सः परगामी अस्ति यत् फलम् विदधाति अस्ति तत् परगामी एव अस्ति। परगामी अस्ति। अस्तु ब्रह्मा सृष्टि की, ब्रह्मा विधान अथवा धारण करके अपने को क्या लेना चाहेंगे? ब्रह्मा नाम ईश्वरः। वेदांत दर्शन दृष्ट्या वदन्नस्मि। ब्रह्मा उत्पादकः, पालकः, संहारकः एकः एव। द्वौ वा त्रयः न सन्ति, ईश्वरः एकः एव अस्ति। ईश्वरस्तु अनिच्छावान् भवति। इच्छाशक्तिः ईश्वरे न भवति, मह्यम् एतदपेक्षितं तदपेक्षितम् इति न भवति। अतः तस्य यत्किमपि कर्म तत् तस्मै स्वस्मै नास्ति, का अपेक्षा अस्ति, परस्मै एव अस्ति। अतः विदधाति इति वेदः। परन्तु विद विद विधाता इति तत्र महोदय विधत्ते इति अर्थः। न न, विधाता इत्यत्र विशेषेण दधाति इत्येव अस्ति, विधि इत्यत्र अस्ति। अत्र पश्यतु, अच्छा विधत्ते विधि इति विधि विधि। तत्रापि प्रकारान्तरेण अर्थसमन्वयनं करणीयम्। नाम अत्र आत्मनेपदं यदि अस्ति, विधत्ते इति यदि उच्यते, तर्हि विधेः विधानस्य यत् फलम् अस्ति तस्य तर्हि तत् आत्मगामी गतं खलु, आत्मगामित्वं तस्य गतं खलु। एवं खलु? तत् तत् तथा व्युत्पत्तिश्चेत् तर्हि तत्र अद्वैतवादः आगच्छति। नाम शतकोटिदरिद्राणाम् अनन्तकोटि उपायः, अर्थात् सर्वं खलु इदं ब्रह्म इत्युच्यते। अतः वस्तुतः यत्किमपि सः कुर्वन् अस्ति, सः परस्मै न कुर्वन् अस्ति, सः स्वस्मै एव कुर्वन् अस्ति। यत् किमर्थं, सर्वं खलु इदं ब्रह्म इति। अपि च अस्तु महोदय। वस्तुतः मम पक्षः अत्र कः इति तु समन्वयन प्रकारस्य कश्चन अन्यः उपायः। अत्र भवान् विधत्ते इत्यस्य अपेक्षया विदधाति इति कथयति चेदपि विधि इति रूपं तु सिद्ध्यत्येव खलु। ये तो व्याख्याकार ने विधत्ते बोल दिया इसलिए चलो हम पढ़ लेते हैं, जरूरी नहीं है विधत्ते बोलना है। हटाओ इसको। अगर आपको परगामी फल की ही विवक्षा है ब्रह्मा के क्रिया की, तो आप यहां पर विदधाति बोल लीजिए। यतः विधत्ते इत्यत्र यथा वि उपसर्गपूर्वकः धा धातुः अस्ति, तद्वद् विदधाति इत्यत्रापि वि उपसर्गपूर्वकः धा धातुः अस्ति एव खलु। अतः विदधाति इति विधि इत्यपि वक्तुं शक्यते, नास्ति क्लेशः। परन्तु आत्मगामित्वे अपि फलं तत्र व्याख्याभेदेन समन्वयनं भवति महोदय। अस्तु महोदय, धन्यवादः। आम्, तर्हि इतः परं विष्णोः नामानि, इदानीं ब्रह्मणः पूजा कृता, इदानीं विष्णोः पूजाम् अग्रिमे पाठे करिष्यामः। अन्यः कोऽपि प्रश्नश्चेत् भवन्तः प्रष्टुम् अर्हन्ति, अन्यथा वयम् अद्यतनपाठम् उपसंहृतिं नयामः। अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च अमरकोश इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे षोडश एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः।